श्रीगणेशाय नमः। अथ श्री गोपाल स्तोत्र। वक्षस्थले मणिमयाभरणाभिरामे कल्याणकल्पलतिकां कमलां वहन्तं वक्त्रे दधानमतिसुन्दरमन्दहासं संचिन्तयामि नृपगोपकुमारवेशं वेदान्तमस्तकगिरां प्रथमाभिधेयं गोपालबालवनिता भवने निधेयं नन्दाङ्गनानयनपङ्कजभागधेयं संचिन्तयामि नृपगोपकुमारवेशं काञ्चीकलापकमनीयकटिप्रदेशं कान्तासहस्रकुचमण्डलमण्डनीयं कामं विशालनयनं करुणैकसिन्धुं संचिन्तयामि नृपगोपकुमारवेशम् आजानुदीर्घभुजमञ्चितकञ्जनाभम् आलोलनेत्रमसितोत्पलकर्णपूरम् आरूढपक्षिपतिमाश्रितकालमेघं संचिन्तयामि नृपगोपकुमारवेशम् फुल्लातसीकुसुमकान्तिमुषं कुमारं सौन्दर्यसेवधिमुदारगुणाभिरामं लक्ष्म्यालयं कलितकौस्तुभमम्बुजाक्षं संचिन्तयामि नृपगोपकुमारवेशम् हस्तारविन्दयुगलीधृतशङ्खचक्र पीताम्बरं मकरकुण्डलदीप्तगण्डं हाराभिराममभिरामकराङ्गुलीयं संचिन्तयामि नृपगोपकुमारवेशम् कन्दर्पकान्तिमरुणाधरमायताक्षं कस्तूरिकातिलकशोभितफालभागं पूर्णेन्दुबिम्बवदनं मधुरावलोकं संचिन्तयामि नृपगोपकुमारवेशम् बालं बालं बालमेव स्मरामः नीलं नीलं नीलमालोकयामः गोपं गोपं गोपमेवाश्रयामः बालं नीलं गोपवेशं भजामः वीक्ष्य नीलालकावृतमुखं तव कुण्डलश्री गण्डस्थलाधरसुधां सदयावलोकं दत्ताभयं च भुजदण्डयुगं विलोक्य वक्षः श्रियो विहरणं च भवाम दासाः दन्तेषु मरुतो देवा जिह्वायां तु सरस्वती खुरमध्ये तु गन्धर्वाः खुराग्रेषु च पन्नगाः सर्वसन्धिषु साध्याश्च चन्द्रादित्यौ तु लोचने ककुदे सर्वनक्षत्रा लाङ्गूले धर्म आश्रितः अपाने सर्वतीर्थानि प्रसवे जाह्नवी नदी नानाद्वीपसमाकीर्णा चत्वारः सागरास्तथा ऋषयो रोमकूपेषु गोमये पद्मधारिणी रोमेषु सन्ति विद्याश्च त्वक्केशेषु अयनद्वयं धैर्यं धृतिश्च शान्तिश्च पुष्टिः वृद्धिस्तथैव च स्मृतिर्मेधा तथा लज्जा वपुः कीर्तिः तथैव च विद्या शान्तिर्मतिः चैव सन्नतिः परमा तथा गच्छन्तम् अनुगच्छन्ति एता गावो न संशयः वक्षस्थले मणिमयाभरणाभिरामे कल्याणकल्पलतिकां कमलां वहन्तं वक्त्रे दधानमतिसुन्दरमन्दहासं संचिन्तयामि नृपगोपकुमारवेशं वेदान्तमस्तकगिरां प्रथमाभिधेयं गोपालबालवनिता भवने निधेयं नन्दाङ्गनानयनपङ्कजभागधेयं
सञ्चिन्तयामि नृपगोपकुमारवेशम् काञ्चीकलापकमनीयकटिप्रदेशम् कान्तासहस्रकुचमण्डलमण्डनीयम् कामं विशालनयनं करुणैकसिन्धुं सञ्चिन्तयामि नृपगोपकुमारवेशम् आजानुदीर्घभुजमञ्चितकञ्जनाभम् आलोलनेत्रमसितोत्पलकर्णपूरम् आरूढपक्षिपतिमाश्रितकालमेघम् सञ्चिन्तयामि नृपगोपकुमारवेशम् फुल्लातसीकुसुमकान्तिमुषं कुमारम् सौन्दर्यसेवधिमुदारगुणाभिरामम् लक्ष्म्यालयं कलितकौस्तुभमम्बुजाक्षम् सञ्चिन्तयामि नृपगोपकुमारवेशम् हस्तारविन्दयुगलीधृतशङ्खचक्र पीताम्बरं मकरकुण्डलदीप्तगण्डम् हाराभिराममभिरामकराङ्गुलीयम् सञ्चिन्तयामि नृपगोपकुमारवेशम् कन्दर्पकान्तिमरुणाधरमायताक्षम् कस्तूरिकातिलकशोभितफालभागम् पूर्णेन्दुबिम्बवदनं मधुरावलोकम् सञ्चिन्तयामि नृपगोपकुमारवेशम् बालं बालं बालमेव स्मरामः नीलं नीलं नीलमालोकयामः गोपं गोपं गोपमेवाश्रयामः बालं नीलं गोपवेशं भजामः वीक्ष्या नीलालकावृतमुखं तव कुण्डलश्री गण्डस्थलाधरसुधां सदयावलोकम् दत्ताभयं च भुजदण्डयुगं विलोक्य वक्षः श्रियो विहरणं च भवाम दासाः दन्तेषु मरुतो देवा जिह्वायां तु सरस्वती खुरमध्ये तु गन्धर्वाः खुराग्रेषु च पन्नगाः सर्वसन्धिषु साध्याश्च चन्द्रादित्यौ तु लोचने ककुदे सर्वनक्षत्रा लाङ्गूले धर्म आश्रितः अपाने सर्वतीर्थानि प्रसवे जाह्नवी नदी नानाद्वीपसमाकीर्णा चत्वारः सागरास्तथा ऋषयो रोमकूपेषु गोमये पद्मधारिणी रोमेषु सन्ति विद्याश्च त्वक्केशेषु अयनद्वयम् धैर्यं धृतिश्च शान्तिश्च पुष्टिः वृद्धिस्तथैव च स्मृतिर्मेधा तथा लज्जा वपुः कीर्तिः तथैव च विद्या शान्तिर्मतिः चैव सन्नतिः परमा तथा गच्छन्तम् अनुगच्छन्ति एता गावो न संशयः वक्षस्थले मणिमयाभरणाभिरामे कल्याणकल्पलतिकां कमलां वहन्तं वक्त्रे दधानमतिसुन्दरमन्दहासं सञ्चिन्तयामि नृपगोपकुमारवेशं वेदान्तमस्तकगिरां प्रथमाभिधेयं गोपालबालवनिता भवने निधेयम् नन्दाङ्गनानयनपङ्कजभागधेयं सञ्चिन्तयामि नृपगोपकुमारवेशम् काञ्चीकलापकमनीयकटिप्रदेशं कान्तासहस्रकुचमण्डलमण्डनीयं कामं विशालनयनं करुणैकसिन्धुं सञ्चिन्तयामि नृपगोपकुमारवेशम् आजानुदीर्घभुजमञ्चितकञ्जनाभम् आलोलनेत्रमसितोत्पलकर्णपूरम् आरूढपक्षिपतिमाश्रितकालमेघम् सञ्चिन्तयामि नृपगोपकुमारवेशम्
फुल्लातसी कुसुमकान्तिमुषं कुमारं सौन्दर्यसेवधिमुदारगुणाभिरामं लक्ष्म्यालयं कलितकौस्तुभमम्बुजाक्षं सञ्चिन्तयामि नृपगोपकुमारवेशं हस्तारविन्दयुगलीधृतशङ्खचक्र पीताम्बरं मकरकुण्डलदीप्तगण्डं हाराभिराममभिरामकराङ्गुलीयं सञ्चिन्तयामि नृपगोपकुमारवेशं कन्दर्पकान्तिमरुणाधरमायताक्षं कस्तूरिकातिलकशोभितफालभागं पूर्णेन्दुबिम्बवदनं मधुरावलोकं सञ्चिन्तयामि नृपगोपकुमारवेशं बालं बालं बालमेव स्मरामः नीलं नीलं नीलमालोकयामः गोपं गोपं गोपमेवाश्रयामः बालं नीलं गोपवेशं भजामः वीक्ष्या नीलालकावृतमुखं तव कुण्डलश्री गण्डस्थलाधरसुधां सदयावलोकं दत्ताभयं च भुजदण्डयुगं विलोक्य वक्षः श्रियो विहरणं च भवाम दासाः दन्तेषु मरुतो देवा जिह्वायां तु सरस्वती खुरमध्ये तु गन्धर्वाः खुराग्रेषु च पन्नगाः सर्वसन्धिषु साध्याश्च चन्द्रादित्यौ तु लोचने ककुदे सर्वनक्षत्रा लाङ्गूले धर्म आश्रितः अपाने सर्वतीर्थानि प्रसवे जाह्नवी नदी नानाद्वीपसमाकीर्णा चत्वारः सागरास्तथा ऋषयो रोमकूपेषु गोमये पद्मधारिणी रोमेषु सन्ति विद्याश्च त्वक्केशेषु अयनद्वयं धैर्यं धृतिश्च शान्तिश्च पुष्टिः वृद्धिस्तथैव च स्मृतिर्मेधा तथा लज्जा वपुः कीर्तिः तथैव च विद्या शान्तिर्मतिः चैव सन्नतिः परमा तथा गच्छन्तम् अनुगच्छन्ति एता गावो न संशयः वक्षस्थले मणिमयाभरणाभिरामे कल्याणकल्पलतिकां कमलां वहन्तं वक्त्रे दधानमतिसुन्दरमन्दहासं सञ्चिन्तयामि नृपगोपकुमारवेशं वेदान्तमस्तकगिरां प्रथमाभिधेयं गोपालबालवनिता भवने निधेयं नन्दाङ्गनानयनपङ्कजभागधेयं सञ्चिन्तयामि नृपगोपकुमारवेशं काञ्चीकलापकमनीयकटिप्रदेशं कान्तासहस्रकुचमण्डलमण्डनीयं कामं विशालनयनं करुणैकसिन्धुं सञ्चिन्तयामि नृपगोपकुमारवेशम् आजानुदीर्घभुजमञ्चितकञ्जनाभम् आलोलनेत्रमसितोत्पलकर्णपूरम् आरूढपक्षिपतिमाश्रितकालमेघं सञ्चिन्तयामि नृपगोपकुमारवेशं फुल्लातसी कुसुमकान्तिमुषं कुमारं सौन्दर्यसेवधिमुदारगुणाभिरामं लक्ष्म्यालयं कलितकौस्तुभमम्बुजाक्षं सञ्चिन्तयामि नृपगोपकुमारवेशं हस्तारविन्दयुगलीधृतशङ्खचक्र पीताम्बरं मकरकुण्डलदीप्तगण्डं हाराभिराममभिरामकराङ्गुलीयं सञ्चिन्तयामि नृपगोपकुमारवेशं कन्दर्पकान्तिमरुणाधरमायताक्षं
कस्तूरिकातिलकशोभितफालभागं पूर्णेन्दुबिम्बवदनं मधुरावलोकं सञ्चिन्तयामि नृपगोपकुमारवेशम् बालं बालं बालमेव स्मरामः नीलं नीलं नीलमालोकयामः गोपं गोपं गोपमेवाश्रयामः बालं नीलं गोपवेशं भजामः वीक्ष्या नीलालकावृतमुखं तव कुण्डलश्री गण्डस्थलाधरसुधां सदयावलोकम् दत्ताभयं च भुजदण्डयुगं विलोक्य वक्षः श्रियो विहरणं च भवाम दासाः दन्तेषु मरुतो देवा जिह्वायां तु सरस्वती खुरमध्ये तु गन्धर्वाः खुराग्रेषु च पन्नगाः सर्वसन्धिषु साध्याश्च चन्द्रादित्यौ तु लोचने ककुदे सर्वनक्षत्रा लाङ्गूले धर्म आश्रितः अपाने सर्वतीर्थानि प्रसवे जाह्नवी नदी नानाद्वीपसमाकीर्णा चत्वारः सागरास्तथा ऋषयो रोमकूपेषु गोमये पद्मधारिणी रोमेषु सन्ति विद्याश्च त्वक्केशेषु अयनद्वयं धैर्यं धृतिश्च शान्तिश्च पुष्टिः वृद्धिस्तथैव च स्मृतिर्मेधा तथा लज्जा वपुः कीर्तिः तथैव च विद्या शान्तिर्मतिः चैव सन्नतिः परमा तथा गच्छन्तम् अनुगच्छन्ति एता गावो न संशयः वक्षस्थले मणिमयाभरणाभिरामे कल्याणकल्पलतिकां कमलां वहन्तं वक्त्रे दधानमतिसुन्दरमन्दहासं सञ्चिन्तयामि नृपगोपकुमारवेशं वेदान्तमस्तकगिरां प्रथमाभिधेयं गोपालबालवनिता भवने निधेयं नन्दाङ्गनानयनपङ्कजभागधेयं सञ्चिन्तयामि नृपगोपकुमारवेशं काञ्चीकलापकमनीयकटिप्रदेशं कान्तासहस्रकुचमण्डलमण्डनीयं कामं विशालनयनं करुणैकसिन्धुं सञ्चिन्तयामि नृपगोपकुमारवेशम् आजानुदीर्घभुजमञ्चितकञ्जनाभम् आलोलनेत्रमसितोत्पलकर्णपूरम् आरूढपक्षिपतिमाश्रितकालमेघम् सञ्चिन्तयामि नृपगोपकुमारवेशम् फुल्लातसीकुसुमकान्तिमुषं कुमारम् सौन्दर्यसेवधिमुदारगुणाभिरामं लक्ष्म्यालयं कलितकौस्तुभमम्बुजाक्षं सञ्चिन्तयामि नृपगोपकुमारवेशम् हस्तारविन्दयुगलीधृतशङ्खचक्र पीताम्बरं मकरकुण्डलदीप्तगण्डं हाराभिराममभिरामकराङ्गुलीयं सञ्चिन्तयामि नृपगोपकुमारवेशम् कन्दर्पकान्तिमरुणाधरमायताक्षं कस्तूरिकातिलकशोभितफालभागं पूर्णेन्दुबिम्बवदनं मधुरावलोकं सञ्चिन्तयामि नृपगोपकुमारवेशम् बालं बालं बालमेव स्मरामः नीलं नीलं नीलमालोकयामः गोपं गोपं गोपमेवाश्रयामः बालं नीलं गोपवेशं भजामः वीक्ष्या नीलालकावृतमुखं तव कुण्डलश्री गण्डस्थलाधरसुधां सदयावलोकम्
दत्ताभयं च भुजदण्डयुगं विलोक्य वक्षः श्रियो विहरणं च भवाम दासाः। दन्तेषु मरुतो देवा जिह्वायां तु सरस्वती खुरमध्ये तु गन्धर्वाः खुराग्रेषु च पन्नगाः सर्वसन्धिषु साध्याश्च चन्द्रादित्यौ तु लोचने ककुदे सर्वनक्षत्रा लाङ्गूले धर्म आश्रितः अपाने सर्वतीर्थानि प्रसवे जाह्नवी नदी नानाद्वीपसमाकीर्णा चत्वारः सागरास्तथा ऋषयो रोमकूपेषु गोमये पद्मधारिणी रोमेषु सन्ति विद्याश्च त्वक्केशेषु अयनद्वयं धैर्यं धृतिश्च शान्तिश्च पुष्टिः वृद्धिस्तथैव च स्मृतिर्मेधा तथा लज्जा वपुः कीर्तिः तथैव च विद्या शान्तिर्मतिः चैव सन्नतिः परमा तथा गच्छन्तम् अनुगच्छन्ति एता गावो न संशयः। वक्षस्थले मणिमयाभरणाभिरामे कल्याणकल्पलतिकां कमलां वहन्तं वक्त्रे दधानमतिसुन्दरमन्दहासं सञ्चिन्तयामि नृपगोपकुमारवेशं वेदान्तमस्तकगिरां प्रथमाभिधेयं गोपालबालवनिता भवने निधेयं नन्दाङ्गनानयनपङ्कजभागधेयं सञ्चिन्तयामि नृपगोपकुमारवेशं काञ्चीकलापकमनीयकटिप्रदेशं कान्तासहस्रकुचमण्डलमण्डनीयं कामं विशालनयनं करुणैकसिन्धुं सञ्चिन्तयामि नृपगोपकुमारवेशम् आजानुदीर्घभुजमञ्चितकञ्जनाभम् आलोलनेत्रमसितोत्पलकर्णपूरम् आरूढपक्षिपतिमाश्रितकालमेघं सञ्चिन्तयामि नृपगोपकुमारवेशं फुल्लातसीकुसुमकान्तिमुषं कुमारं सौन्दर्यसेवधिमुदारगुणाभिरामं लक्ष्म्यालयं कलितकौस्तुभमम्बुजाक्षं सञ्चिन्तयामि नृपगोपकुमारवेशम् हस्तारविन्दयुगलीधृतशङ्खचक्र पीताम्बरं मकरकुण्डलदीप्तगण्डं हाराभिराममभिरामकराङ्गुलीयं सञ्चिन्तयामि नृपगोपकुमारवेशं कन्दर्पकान्तिमरुणाधरमायताक्षं कस्तूरिकातिलकशोभितफालभागं पूर्णेन्दुबिम्बवदनं मधुरावलोकं सञ्चिन्तयामि नृपगोपकुमारवेशं बालं बालं बालमेव स्मरामः नीलं नीलं नीलमालोकयामः गोपं गोपं गोपमेवाश्रयामः बालं नीलं गोपवेशं भजामः वीक्ष्या नीलालकावृतमुखं तव कुण्डलश्री गण्डस्थलाधरसुधां सदयावलोकं दत्ताभयं च भुजदण्डयुगं विलोक्य वक्षः श्रियो विहरणं च भवाम दासाः दन्तेषु मरुतो देवा जिह्वायां तु सरस्वती खुरमध्ये तु गन्धर्वाः खुराग्रेषु च पन्नगाः सर्वसन्धिषु साध्याश्च चन्द्रादित्यौ तु लोचने ककुदे सर्वनक्षत्रा लाङ्गूले धर्म आश्रितः अपाने सर्वतीर्थानि प्रसवे जाह्नवी नदी नानाद्वीपसमाकीर्णा
चत्वारः सागरास्तथा ऋषयो रोमकूपेषु गोमये पद्मधारिणी रोमेषु सन्ति विद्याश्च त्वक्केशेषु अयनद्वयं धैर्यं धृतिश्च शान्तिश्च पुष्टिः वृद्धिस्तथैव च स्मृतिर्मेधा तथा लज्जा वपुः कीर्तिः तथैव च विद्या शान्तिर्मतिः चैव सन्नतिः परमा तथा गच्छन्तम् अनुगच्छन्ति एता गावो न संशयः वक्षस्थले मणिमयाभरणाभिरामे कल्याणकल्पलतिकां कमलां वहन्तं वक्त्रे दधानमतिसुन्दरमन्दहासं सञ्चिन्तयामि नृपगोपकुमारवेशं वेदान्तमस्तकगिरां प्रथमाभिधेयं गोपालबालवनिता भवने निधेयं नन्दाङ्गनानयनपङ्कजभागधेयं सञ्चिन्तयामि नृपगोपकुमारवेशं काञ्चीकलापकमनीयकटिप्रदेशं कान्तासहस्रकुचमण्डलमण्डनीयं कामं विशालनयनं करुणैकसिन्धुं सञ्चिन्तयामि नृपगोपकुमारवेशम् आजानुदीर्घभुजमञ्चितकञ्जनाभम् आलोलनेत्रमसितोत्पलकर्णपूरम् आरूढपक्षिपतिमाश्रितकालमेघम् सञ्चिन्तयामि नृपगोपकुमारवेशम् फुल्लातसीकुसुमकान्तिमुषं कुमारम् सौन्दर्यसेवधिमुदारगुणाभिरामं लक्ष्म्यालयं कलितकौस्तुभमम्बुजाक्षं सञ्चिन्तयामि नृपगोपकुमारवेशम् हस्तारविन्दयुगलीधृतशङ्खचक्र पीताम्बरं मकरकुण्डलदीप्तगण्डं हाराभिराममभिरामकराङ्गुलीयं सञ्चिन्तयामि नृपगोपकुमारवेशम् कन्दर्पकान्तिमरुणाधरमायताक्षं कस्तूरिकातिलकशोभितफालभागं पूर्णेन्दुबिम्बवदनं मधुरावलोकं सञ्चिन्तयामि नृपगोपकुमारवेशम् बालं बालं बालमेव स्मरामः नीलं नीलं नीलमालोकयामः गोपं गोपं गोपमेवाश्रयामः बालं नीलं गोपवेशं भजामः वीक्ष्या नीलालकावृतमुखं तव कुण्डलश्री गण्डस्थलाधरसुधां सदयावलोकम् दत्ताभयं च भुजदण्डयुगं विलोक्य वक्षः श्रियो विहरणं च भवाम दासाः दन्तेषु मरुतो देवा जिह्वायां तु सरस्वती खुरमध्ये तु गन्धर्वाः खुराग्रेषु च पन्नगाः सर्वसन्धिषु साध्याश्च चन्द्रादित्यौ तु लोचने ककुदे सर्वनक्षत्रा लाङ्गूले धर्म आश्रितः अपाने सर्वतीर्थानि प्रसवे जाह्नवी नदी नानाद्वीपसमाकीर्णा चत्वारः सागरास्तथा ऋषयो रोमकूपेषु गोमये पद्मधारिणी रोमेषु सन्ति विद्याश्च त्वक्केशेषु अयनद्वयं धैर्यं धृतिश्च शान्तिश्च पुष्टिः वृद्धिस्तथैव च स्मृतिर्मेधा तथा लज्जा वपुः कीर्तिः तथैव च विद्या शान्तिर्मतिः चैव सन्नतिः परमा तथा गच्छन्तम् अनुगच्छन्ति एता गावो न संशयः वक्षस्थले मणिमयाभरणाभिरामे
कल्याणकल्पलतिकां कमलां वहन्तं वक्त्रे दधानमतिसुन्दरमन्दहासं संचिन्तयामि नृपगोपकुमारवेशं वेदान्तमस्तकगिरां प्रथमाभिधेयं गोपालबालवनिता भवने निधेयं नन्दाङ्गनानयनपङ्कजभागधेयं संचिन्तयामि नृपगोपकुमारवेशं काञ्चीकलापकमनीयकटिप्रदेशं कान्तासहस्रकुचमण्डलमण्डनीयं कामं विशालनयनं करुणैकसिन्धुं संचिन्तयामि नृपगोपकुमारवेशम् आजानुदीर्घभुजमञ्चितकञ्जनाभम् आलोलनेत्रमसितोत्पलकर्णपूरम् आरूढपक्षिपतिमाश्रितकालमेघं संचिन्तयामि नृपगोपकुमारवेशम् फुल्लातसीकुसुमकान्तिमुषं कुमारं सौन्दर्यसेवधिमुदारगुणाभिरामं लक्ष्म्यालयं कलितकौस्तुभमम्बुजाक्षं संचिन्तयामि नृपगोपकुमारवेशं हस्तारविन्दयुगलीधृतशङ्खचक्र पीताम्बरं मकरकुण्डलदीप्तगण्डं हाराभिराममभिरामकराङ्गुलीयं संचिन्तयामि नृपगोपकुमारवेशं कन्दर्पकान्तिमरुणाधरमायताक्षं कस्तूरिकातिलकशोभितफालभागं पूर्णेन्दुबिम्बवदनं मधुरावलोकं संचिन्तयामि नृपगोपकुमारवेशं बालं बालं बालमेव स्मरामः नीलं नीलं नीलमालोकयामः गोपं गोपं गोपमेवाश्रयामः बालं नीलं गोपवेशं भजामः वीक्ष्य नीलालकावृतमुखं तव कुण्डलश्री गण्डस्थलाधरसुधां सदयावलोकं दत्ताभयं च भुजदण्डयुगं विलोक्य वक्षः श्रियो विहरणं च भवाम दासाः दन्तेषु मरुतो देवा जिह्वायां तु सरस्वती खुरमध्ये तु गन्धर्वाः खुराग्रेषु च पन्नगाः सर्वसन्धिषु साध्याश्च चन्द्रादित्यौ तु लोचने ककुदे सर्वनक्षत्रा लाङ्गूले धर्म आश्रितः अपाने सर्वतीर्थानि प्रसवे जाह्नवी नदी नानाद्वीपसमाकीर्णा चत्वारः सागरास्तथा ऋषयो रोमकूपेषु गोमये पद्मधारिणी रोमेषु सन्ति विद्याश्च त्वक्केशेषु अयनद्वयं धैर्यं धृतिश्च शान्तिश्च पुष्टिः वृद्धिस्तथैव च स्मृतिर्मेधा तथा लज्जा वपुः कीर्तिः तथैव च विद्या शान्तिर्मतिः चैव सन्नतिः परमा तथा गच्छन्तम् अनुगच्छन्ति एता गावो न संशयः वक्षस्थले मणिमयाभरणाभिरामे कल्याणकल्पलतिकां कमलां वहन्तं वक्त्रे दधानमतिसुन्दरमन्दहासं संचिन्तयामि नृपगोपकुमारवेशं वेदान्तमस्तकगिरां प्रथमाभिधेयं गोपालबालवनिता भवने निधेयं नन्दाङ्गनानयनपङ्कजभागधेयं संचिन्तयामि नृपगोपकुमारवेशं काञ्चीकलापकमनीयकटिप्रदेशं कान्तासहस्रकुचमण्डलमण्डनीयं कामं विशालनयनं
करुणैकसिन्धुं सञ्चिन्तयामि नृपगोपकुमारवेशम् आजानुदीर्घभुजमञ्चितकञ्जनाभम् आलोलनेत्रमसितोत्पलकर्णपूरम् आरूढपक्षिपतिमाश्रितकालमेघम् सञ्चिन्तयामि नृपगोपकुमारवेशम् फुल्लातसीकुसुमकान्तिमुषं कुमारम् सौन्दर्यसेवधिमुदारगुणाभिरामम् लक्ष्म्यालयं कलितकौस्तुभमम्बुजाक्षं सञ्चिन्तयामि नृपगोपकुमारवेशम् हस्तारविन्दयुगलीधृतशङ्खचक्र पीताम्बरं मकरकुण्डलदीप्तगण्डं हाराभिराममभिरामकराङ्गुलीयं सञ्चिन्तयामि नृपगोपकुमारवेशम् कन्दर्पकान्तिमरुणाधरमायताक्षं कस्तूरिकातिलकशोभितफालभागं पूर्णेन्दुबिम्बवदनं मधुरावलोकं सञ्चिन्तयामि नृपगोपकुमारवेशम् बालं बालं बालमेव स्मरामः नीलं नीलं नीलमालोकयामः गोपं गोपं गोपमेवाश्रयामः बालं नीलं गोपवेशं भजामः वीक्ष्या नीलालकावृतमुखं तव कुण्डलश्री गण्डस्थलाधरसुधां सदयावलोकम् दत्ताभयं च भुजदण्डयुगं विलोक्य वक्षः श्रियो विहरणं च भवाम दासाः दन्तेषु मरुतो देवा जिह्वायां तु सरस्वती खुरमध्ये तु गन्धर्वाः खुराग्रेषु च पन्नगाः सर्वसन्धिषु साध्याश्च चन्द्रादित्यौ तु लोचने ककुदे सर्वनक्षत्रा लाङ्गूले धर्म आश्रितः अपाने सर्वतीर्थानि प्रसवे जाह्नवी नदी नानाद्वीपसमाकीर्णा चत्वारः सागरास्तथा ऋषयो रोमकूपेषु गोमये पद्मधारिणी रोमेषु सन्ति विद्याश्च त्वक्केशेषु अयनद्वयं धैर्यं धृतिश्च शान्तिश्च पुष्टिः वृद्धिस्तथैव च स्मृतिर्मेधा तथा लज्जा वपुः कीर्तिः तथैव च विद्या शान्तिर्मतिः चैव सन्नतिः परमा तथा गच्छन्तम् अनुगच्छन्ति एता गावो न संशयः वक्षस्थले मणिमयाभरणाभिरामे कल्याणकल्पलतिकां कमलां वहन्तं वक्त्रे दधानमतिसुन्दरमन्दहासं सञ्चिन्तयामि नृपगोपकुमारवेशम् वेदान्तमस्तकगिरां प्रथमाभिधेयं गोपालबालवनिता भवने निधेयं नन्दाङ्गनानयनपङ्कजभागधेयं सञ्चिन्तयामि नृपगोपकुमारवेशम् काञ्चीकलापकमनीयकटिप्रदेशं कान्तासहस्रकुचमण्डलमण्डनीयं कामं विशालनयनं करुणैकसिन्धुं सञ्चिन्तयामि नृपगोपकुमारवेशम् आजानुदीर्घभुजमञ्चितकञ्जनाभम् आलोलनेत्रमसितोत्पलकर्णपूरम् आरूढपक्षिपतिमाश्रितकालमेघम् सञ्चिन्तयामि नृपगोपकुमारवेशम् फुल्लातसीकुसुमकान्तिमुषं कुमारम् सौन्दर्यसेवधिमुदारगुणाभिरामम् लक्ष्म्यालयं कलितकौस्तुभमम्बुजाक्षं
सञ्चिन्तयामि नृपगोपकुमारवेशम् हस्तारविन्दयुगलीधृतशङ्खचक्र पीताम्बरं मकरकुण्डलदीप्तगण्डं हाराभिराममभिरामकराङ्गुलीयं सञ्चिन्तयामि नृपगोपकुमारवेशम् कन्दर्पकान्तिमरुणाधरमायताक्षं कस्तूरिकातिलकशोभितफालभागं पूर्णेन्दुबिम्बवदनं मधुरावलोकं सञ्चिन्तयामि नृपगोपकुमारवेशम् बालं बालं बालमेव स्मरामः नीलं नीलं नीलमालोकयामः गोपं गोपं गोपमेवाश्रयामः बालं नीलं गोपवेशं भजामः वीक्ष्या नीलालकावृतमुखं तव कुण्डलश्री गण्डस्थलाधरसुधां सदयावलोकं दत्ताभयं च भुजदण्डयुगं विलोक्य वक्षः श्रियो विहरणं च भवाम दासाः दन्तेषु मरुतो देवा जिह्वायां तु सरस्वती खुरमध्ये तु गन्धर्वाः खुराग्रेषु च पन्नगाः सर्वसन्धिषु साध्याश्च चन्द्रादित्यौ तु लोचने ककुदे सर्वनक्षत्रा लाङ्गूले धर्म आश्रितः अपाने सर्वतीर्थानि प्रसवे जाह्नवी नदी नानाद्वीपसमाकीर्णा चत्वारः सागरास्तथा ऋषयो रोमकूपेषु गोमये पद्मधारिणी रोमेषु सन्ति विद्याश्च त्वक्केशेषु अयनद्वयं धैर्यं धृतिश्च शान्तिश्च पुष्टिः वृद्धिस्तथैव च स्मृतिर्मेधा तथा लज्जा वपुः कीर्तिः तथैव च विद्या शान्तिर्मतिः चैव सन्नतिः परमा तथा गच्छन्तम् अनुगच्छन्ति एता गावो न संशयः वक्षस्थले मणिमयाभरणाभिरामे कल्याणकल्पलतिकां कमलां वहन्तम् वक्त्रे दधानमतिसुन्दरमन्दहासं सञ्चिन्तयामि नृपगोपकुमारवेशम् वेदान्तमस्तकगिरां प्रथमाभिधेयं गोपालबालवनिता भवने निधेयं नन्दाङ्गनानयनपङ्कजभागधेयं सञ्चिन्तयामि नृपगोपकुमारवेशम् काञ्चीकलापकमनीयकटिप्रदेशं कान्तासहस्रकुचमण्डलमण्डनीयं कामं विशालनयनं करुणैकसिन्धुं सञ्चिन्तयामि नृपगोपकुमारवेशम् आजानुदीर्घभुजमञ्चितकञ्जनाभम् आलोलनेत्रमसितोत्पलकर्णपूरम् आरूढपक्षिपतिमाश्रितकालमेघम् सञ्चिन्तयामि नृपगोपकुमारवेशम् फुल्लातसीकुसुमकान्तिमुषं कुमारं सौन्दर्यसेवधिमुदारगुणाभिरामं लक्ष्म्यालयं कलितकौस्तुभमम्बुजाक्षं सञ्चिन्तयामि नृपगोपकुमारवेशम् हस्तारविन्दयुगलीधृतशङ्खचक्र पीताम्बरं मकरकुण्डलदीप्तगण्डं हाराभिराममभिरामकराङ्गुलीयं सञ्चिन्तयामि नृपगोपकुमारवेशम् कन्दर्पकान्तिमरुणाधरमायताक्षं कस्तूरिकातिलकशोभितफालभागं पूर्णेन्दुबिम्बवदनं मधुरावलोकं सञ्चिन्तयामि नृपगोपकुमारवेशम्
बालं बालं बालमेव स्मरामः नीलं नीलं नीलमालोकयामः गोपं गोपं गोपमेवाश्रयामः बालं नीलं गोपवेशं भजामः वीक्ष्य नीलालकावृतमुखं तव कुण्डलश्री गण्डस्थलाधरसुधां सदयावलोकम् दत्ताभयं च भुजदण्डयुगं विलोक्य वक्षः श्रियो विहरणं च भवाम दासाः दन्तेषु मरुतो देवा जिह्वायां तु सरस्वती खुरमध्ये तु गन्धर्वाः खुराग्रेषु च पन्नगाः सर्वसन्धिषु साध्याश्च चन्द्रादित्यौ तु लोचने ककुदे सर्वनक्षत्रा लाङ्गूले धर्म आश्रितः अपाने सर्वतीर्थानि प्रसवे जाह्नवी नदी नानाद्वीपसमाकीर्णा चत्वारः सागरास्तथा ऋषयो रोमकूपेषु गोमये पद्मधारिणी रोमेषु सन्ति विद्याश्च त्वक्केशेषु अयनद्वयं धैर्यं धृतिश्च शान्तिश्च पुष्टिः वृद्धिस्तथैव च स्मृतिर्मेधा तथा लज्जा वपुः कीर्तिः तथैव च विद्या शान्तिर्मतिः चैव सन्नतिः परमा तथा गच्छन्तम् अनुगच्छन्ति एता गावो न संशयः।